संस्कृत शिक्षा विभागः राजस्थान सर्वकारः। अहम अनिल कुमार सोनी प्राध्यापकः। विद्यार्थिनः कनिष्ठोपाध्याय कक्षायां भवतां स्वागतम् अस्ति। अद्य वयं भवतां पाठ्यक्रमे साहित्यशास्त्रस्य काव्यशास्त्रालोकः प्रथमो भागः इति नाम पुस्तकम् अस्ति। तस्मिन् पुस्तके अद्य वयं स्वप्नवासव दत्तनाटकस्य पात्रपरिचयः पठिष्यामः। स्वप्नवासव दत्तनाटकस्य पात्रपरिचयः यस्मिन् पृष्ठे अस्ति तस्य पृष्ठसंख्या अत्र लिखिता अस्ति। महाकवि भास विरचितस्य स्वप्नवासव दत्तम् इति नाटकस्य पात्रपरिचयः। भवन्तः जानन्ति यत् स्वप्नवासव दत्तम् इति नाटकं महाकवि भासेन विरचितम् अस्ति। पूर्वे वयं महाकवि भासस्य रचनापरिचयः पठितवन्तः। अस्मात् भवन्तः जानन्ति यत् महाकवि भासः 13 नाटकानां रचयिता अस्ति। प्रप्रथमं वयं सर्वे पुरुषपात्राणां विषये पठिष्यामः। पुरुषपात्राणि। प्रथमः सूत्रधारः। सूत्रधारः नाटकस्य प्रारंभकर्ता रंगमंचाध्यक्षश्च भवति। अर्थात् सूत्रधारः नाटकस्य प्रारंभकर्ता रंगमंचस्य अध्यक्षः च। अग्रे सरामः। उदयनः। उदयनः अस्य नाटकस्य नायकः वत्सदेशस्य राजा च। उदयनः सर्वगुणसम्पन्नः धीरललितः नायकः अस्ति। सः उदयनः पराक्रमी क्षत्रियः गंभीर धीरः सुशीलः च अस्ति। तस्य हृदयः दयालुः अस्ति। तृतीयः पात्रम् अस्ति यौगन्धरायणः। एषः यौगन्धरायणः राज्ञः उदयनस्य प्रधानामात्यः। प्रधानामात्यः अर्थात प्रधानमंत्री इति। यौगन्धरायणः उदयनस्य प्रधानामात्यः अस्ति। रुमण्वान्। रुमण्वान् राज्ञः उदयनस्य द्वितीयः मंत्री। अग्रे सरामः। वसन्तकः। वसन्तकः उदयनस्य शृङ्गारसहायकः विदूषकश्च। वस्तुतः वसन्तकः उदयनस्य मित्रम् अस्ति अस्मिन् नाटके। पुनः एषः विदूषकः अपि अस्ति। ब्रह्मचारी। ब्रह्मचारी नामकस्य पात्रस्य अपि योजना अनेन महाकविना कृता। ब्रह्मचारी लावणक ग्रामे अध्ययनरतो विद्यार्थी। काञ्चुकीयः मगधराजस्य अंतःपुरस्य अधिकारी ब्राह्मणः।
द्वितीयः काञ्चुकीयः अवन्ती नृपतेः अंतःपुरस्य अधिकारी ब्राह्मणः। वस्तुतः अंतःपुरेषु एकः अधिकारी रूपेण काञ्चुकीयस्य पदस्थापनं तस्मिन् काले भवति स्म इति ज्ञायते। अस्मात् काञ्चुकीयः मगधराजस्य अंतःपुरस्य अधिकारी, पुनश्च एकः काञ्चुकीयः अवन्ती नृपतेः अंतःपुरस्य अधिकारी ब्राह्मणः अस्ति। अग्रे सरामः। आरुणिः राज्ञः उदयनस्य शत्रुः। आरुणि वस्तुतः नृपस्य उदयनस्य शत्रुनृपः अस्ति। तेन सह तस्य शत्रुता वर्तते। अग्रे सरामः गोपालकपालकौ, अर्थात गोपालकः पालकश्च। प्रद्योतस्य पुत्रौ, गोपालक पालकौ प्रद्योतस्य पुत्रौ आस्ताम्। वासवदत्तायाः भ्रातरौ च। प्रद्योतः एषः अवन्त्याः नृपतिः वासवदत्तायाः पिता च। प्रद्योतः अवन्ती देशस्य नृपः आसीत्। सः वासवदत्तायाः पिता च आसीत्। दर्शकः दर्शकः मगधराजः पद्मावत्याः भ्राता च। दर्शकः अपि नृपः आसीत्। सः मगध देशस्य नृपः आसीत्। सः पद्मावत्याः भ्राता आसीत्। पुष्पकभद्रकौ, पुष्पकः भद्रकः च। पुष्पकभद्रकौ वत्सराजस्य आदेशिकौ। वत्सराजः कः इति तु जानन्ति एव भवन्तः। वत्सराजः उदयनः आसीत्। अतः पुष्पकभद्रकौ वत्सराज उदयनस्य आदेशिकौ आस्ताम्। भटौ मगध नरेशस्य सेवकौ। पुनः पुरुषपात्राणां विषये पठामः। पुनरेकवारं पठामः पुरुषपात्राणि। सूत्रधारः सूत्रधारः नाटकस्य प्रारंभकर्ता, रंगमंचस्य अध्यक्षः च। उदयनः उदयनः अस्य नाटकस्य नायकः। भवन्तः जानन्ति यद् उदयनः वस्तुतः धीरललितः नायकः। सः वासवदत्तायां प्रति अत्यधिकं प्रेमं धारयति स्म। यौगन्धरायणः राज्ञः उदयनस्य प्रधानमन्त्री आसीत् एषः। रुमणवान् रुमणवान् राज्ञः उदयनस्य द्वितीयः मन्त्री आसीत्। वसन्तकः अत्र प्रश्नः अपि भवति यत् स्वप्नवासवदत्तनाटके विदूषकः कः। तस्य प्रश्नस्य उत्तरम् अस्ति वसन्तकः इति। वसन्तकः उदयनस्य शृङ्गारसहायकः, विदूषकश्च। ब्रह्मचारी लावाणकग्रामे अध्ययनरतः विद्यार्थी। काञ्चुकीयः अहं पूर्वमपि उक्तवान् यत् काञ्चुकीयः इति अधिकारी पदम् आसीत् तस्मिन् काले, अथवा नाटकेषु काञ्चुकीयः इति अधिकारी इत्यस्य योजना नाटककारैः कृता अस्ति। काञ्चुकीयः अ मगधराजस्य अन्तःपुरस्य अधिकारी ब्राह्मणः। ब अवन्ती नृपतेः अन्तःपुरस्य अधिकारी ब्राह्मणः। आरुणि आरुणि राज्ञः उदयनस्य शत्रुः।
नृपस्य उदयनस्य शत्रुता अस्ति अनेन नृपेण सह। गोपालक पालकौ, गोपालकः पालकः च गोपालक पालकौ। अत्र द्वन्द्व समासः। प्रद्योतस्य पुत्रौ, गोपालकः पालकः च प्रद्योतस्य पुत्रौ वासवदत्तायाः भ्रातरौ च स्तः अस्मिन् नाटके। प्रद्योतः अवन्त्याः नृपतिः, वासवदत्तायाः पिता च। दर्शकः एषः मगध देशस्य नृपतिः आसीत्, अर्थात् मगधराजः आसीत्। पद्मावत्याः भ्राता च आसीत्। पुष्पकभद्रकौ, पुष्पकः भद्रकस्य। पुष्पकभद्रकौ वत्सराजस्य आदेशिकौ। भटौ मगधनरेशस्य सेवकौ। स्त्रीपात्राणां विषये विचारयामः। स्त्रीपात्राणि। वासवदत्ता एषा उदयनस्य पट्टराज्ञी, पट्टराज्ञी अर्थात पट्टमहिषी, प्रमुखा राज्ञी। एषा प्रद्योतस्य पुत्री आवन्तिका च। अस्मिन् एव नाटके एकस्मिन् स्थाने अस्याः वर्णनम् आवन्तिकारूपेण अस्ति। अस्याः एतन्नाम अस्माकम् अस्ति यतोहि एषा आवन्तिका नरेशस्य पुत्री आसीत्, अवन्ती नरेशस्य पुत्री आसीत्। अस्मात् पद्मावत्याः नगरे एकस्मिन् तपोवने यौगन्धरायणः अस्याः परिचयः आवन्तिकारूपेण कारयति। वासवदत्ता अत्यन्ता बुद्धिमती, कर्तव्यपरायणा च आसीत्। एषा निस्वार्था पत्नी अस्ति। स्वपत्युः कृते सर्वस्वं त्यक्तुम् एषा सदा सर्वदा एव उद्धता भवति। अस्मिन् नाटके पुनः पद्मावती। पद्मावती दर्शकस्य भगिनी अस्ति, उदयनस्य द्वितीय पत्नी च। दर्शकः मगधदेशस्य नृपः आसीत् इति तु भवन्तः पूर्वमेव पठितवन्तः। पद्मावती अस्मिन् नाटके उदयनस्य द्वितीया पत्नी भवति। अंगारवती। अंगारवती वासवदत्तायाः जननी प्रद्योतपत्नी च। अंगारवती वासवदत्तायाः माता अस्ति, प्रद्योतस्य पत्नी च अस्ति। धात्री। धात्री नामकं स्त्रीपात्रम् अस्मिन् पद्मावत्याः उपमाता। पुनः एका अन्या अस्ति वसुन्धरा। वसुन्धरा वासवदत्तायाः उपमाता। चेटी। चेटी पद्मावत्याः विश्वस्ता सेविका। मधुरिका, पद्मिनिका, कुंजरिका एताः सर्वाः पद्मावत्याः सख्यः सन्ति। मधुरिका, पद्मिनिका, कुंजरिका च एताः सर्वाः पद्मावत्याः सख्यः सन्ति। तापसी।
तपोवनस्था वृद्धा स्त्री। तपोवने एका तापसी अस्ति। सा तापसी एका वृद्धा स्त्री अस्ति। सा वृद्धा स्त्रीपात्रम् अस्मिन् नाटके नियोजिता अस्ति। पुनरेकवारं स्त्रीपात्राणां विषये पठामः। स्त्रीपात्राणि। प्रथमा वासवदत्ता। एषा उदयनस्य पट्टराज्ञी प्रद्योतस्य पुत्री अवन्तिका च। वासवदत्तायाः अन्यनाम अस्मिन् नाटके अवन्तिका अपि अस्ति। पुनः प्रश्नं पृच्छामि। वासवदत्तायाः अन्यनाम अस्मिन् नाटके किम् अस्ति? साधु अवन्तिका। अवन्तिका एव। पद्मावती दर्शकस्य भगिनी। प्रश्नरूपेण पश्यामः। दर्शकस्य भगिनी अस्मिन् नाटके का अस्ति? सत्यं पद्मावती। पद्मावती। अंगारवती वासवदत्तायाः माता प्रद्योतपत्नी च। अग्रे सरामः। धात्री। धात्री पद्मावत्याः उपमाता अस्ति। वसुन्धरा। वसुन्धरा वासवदत्तायाः उपमाता अस्ति। धात्री वसुन्धरा च उपमाता रूपेण। धात्री पद्मावत्याः उपमाता, वसुन्धरा वासवदत्तायाः उपमाता। चेटी। चेटी पद्मावत्याः विश्वस्ता सेविका अस्ति अस्मिन् नाटके। मधुरिका, पद्मिनिका, कुञ्जरिका एताः सर्वाः पद्मावत्याः सख्यः सन्ति। तापसी। तापसी तपोवनस्था वृद्धा स्त्री इति। विद्यार्थिनः भवन्तः सर्वे एतेषां पात्राणां नामानि स्वपञ्जिकासु लिखन्तु। पुनः पात्राणां विषये पुनः पुनः पठित्वा पात्राणां नामानि स्मरन्तु इति। धन्यवादाः। संस्कृत शिक्षा विभागः, राजस्थान सर्वकारः।